श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अंतरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अंतरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अंतरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं
रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं
ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यम् रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यम् रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यम् रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं
ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च। श्रीसूर्यस्तोत्रम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽथ तनुर्यजोंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्षचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवामनोभिर्ब्रह्मेन्द्रपूर्वकसुरेणतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं
त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककनाकात्मककालमूर्ति गोकण्ठबन्धनविमोचनमादिदेवम् ॐ चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्ययात्मा जगतस्थुषश्च।